श्रियङ्कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं। चिदेका षडास्य रदिध्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम्। मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं भजे लोकपालं महादेवबालं। यदा सन्निधानं गतमानवा मे भवाम्भोधिपार गतास्ते तदेव इति व्यञ्जयन् सिन्धुतीरे य अस्ते तमीडे पवित्रं पराशक्तिपुत्रम्। यथाप्तेस्तरङ्गा लयं यान्ति तुङ्गाः तथैवापदसन्निधिं सेव्यमाने इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तं। गिरोमन्निवासे नरायेऽधिरूढः तदा पर्वते राजते ते धिरूढः इति वब्रुवन् गन्धशैलाधिरूढः सदेवो मुदे मे सदा षण्मुखोऽस्तु। महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहन्तं लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम्। रणद्धं सखे मञ्जुलेत्यन्तशोणि मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदे मे भवकेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैः भासमाना पणत्किङ्किणी मेखला शोभमाना लसद्धेमपट्टेन विद्योतमानं कटिं भावये स्कन्दते दीप्यमाना। पुलिन्देशकन्या घना भोगतुङ्ग स्तनालिङ्गनाशक्तकाश्मीररागं नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागं। विधुक्लुप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणषण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान्। सदा शारदाश् षण्मृगाङ्कायति स्वः समुद्यन्त एव स्थिताश्चेत् समान्तात् सदा पूर्णबिम्बा
कटाक्षावली भृङ्गसङ्घोज्ज्वलानि सुधास्यन्ति बिम्बा धराणीश सूनो तवालोकये षण्मुखाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रन् दयास्यन्दिषु द्वादश स्वीक्षणेषु मयिषत्कटाक्षः सकृत्पातितश्चेत् भवेत्ते दयाशीलकानामहानिः सुतीक्ष्णोक्तवो मेऽसि जीवेति श्रद्धा जपन्मन्त्रमीशो मुदा जिघ्रते यान् जगद्भारभृद्भयो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डल श्रीलसत्कण्डभागः कटोपीतवासः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्तान् प्रसार्य वयत्यातराच्छङ्करे मातुरङ्कात् समुत्पद्यतात श्रयन्तं कुमारं हराश्लीष्टगात्रां भजे बालमूर्तिम् कुमारेश सूनो गुहस्कन्दसेनपते शक्तिपाणि मयूराधिरूढः पुलिन्दात्मजाकान्तभक्तार्तिहारी प्रभो तारकारे सदा रक्ष मां त्वं प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारि वक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं द्रुतं मे दयालो भवाग्रे गुहात्वम् कृतान्तस्य दूतेषु चण्डेषु कोपात् दहच्छिन्ति भिन्धीति मां तर्जयत्सु मयूरं समारुह्य माभीरिति त्वं पुरः शक्तिपाणिः ममायाहि शीघ्रं प्रणम्य सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारं न वक्तुं शमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनाम अतस्तारकसिंहवक्त्रश्च दैत्यः ममान्तर्हृदिस्थं मनः क्लेशमेकं न हंसि प्रभो क्रीं करोमि त्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्तव धन्यं न याचे भवभक्तिरोधं सदा क्लुप्तबाधं ममाधिं द्रुतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठ क्षयार्ष प्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवब्दत्र भूतिं विलोक्य क्षणात् तारकारे द्रवन्ते दृशी स्कन्दमूर्तिश्रुतौ
चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावः मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणां मन्त्यजाना कपि स्वार्थदाने गुहादैव मन्यं न जाने कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमारा मृगाः पक्षिणो दंशकाये च दुष्टाः तथा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्नासु दूरे विनश्यन्तु ते चूर्णितक्राञ्चशैलजनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चाति बालो भवान् लोकनाथः क्षमस्वापराधं समस्तं महेश नमः केकिने शक्तये चापि तुभ्यं नमच्छागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमन् जयापारधामन् जय मोहकीर्ते जयानन्तमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जय त्वं सदा मुक्तिदानेश सूनो भुजङ्गाख्यवृत्तेन तृप्तं स्तवं यः पठेत् भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलन्त्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरस्यः सदा बालरूपापि वेद्याद्रिहन्त्री महादन्तिवक्त्रापि पञ्चास्य मान्या विधीन्द्रादिमृग्या गणेशाभिधामे विद्धतां श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदिद्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं भजे लोकपालं महादेवबालं यदा सन्निधानं गता मानवामि भवाम्भोधिपारं गतास्ते तदेव इति व्यञ्जयन् सिन्धुतीरे य अस्ते तमीडे पवित्रं पराशक्तिपुत्र
सदा भावये हृत्सरोजे गुहन्तं गिरोमन्निवासे नरायेधिरूढः तदा पर्वते राजते ते धिरूढः इति वब्रुवन् गन्धशैलाधिरूढः सदेवो मुदे मे सदा षण्मुखोऽस्तु। महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं शयामो गुहन्तं लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम्। रणद्धं सखे मञ्जुलेत्यन्तशोणि मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदे मे भवकेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैः भासमाना वणत्किङ्किणी मेखला शोभमाना लसद्धेमपट्टेन विद्योतमानं कटिं भावये स्कन्दते दीप्यमाना। पुलिन्देशकन्या घनाभोगतुङ्ग स्तनालिङ्गनाशक्तकाश्मीररागं नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागं विधुक्लुप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणषण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान्। सदा शारदाश षण्मृगाङ्कायति सुः समुद्यन्त एव स्थिताश्चेत् समान्तात् सदा पूर्णबिम्बः कलङ्कैश्च हीना सदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यं स्फुरन्मन्दहासैः सहंसानि सञ्चत् कटाक्षावली भृङ्गसङ्घोज्ज्वलानि सुधास्यन्ति बिम्बा धराणीशसूनो तवालोकये षण्मुखाम्भोरुहाणि। विशालेषु कर्णान्तदीर्घेष्वजस्रन् दयास्यन्दिषु द्वादशस्वीक्षणेषु मयिषत्कटाक्षः सकृत्पातितश्चेत् भवेत्ते दयाशीलकानामहानिः सुतीक्ष्णोक्तवो मेऽसि जीवेति श्रद्धा जपन्मन्त्रमीशो मुदा जिघ्रते यान् जगद्भारभृद्भय जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः। स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डल श्रीलसत्कण्डभागः कटोपि
वयत्यातराच्छङ्करे मातुरङ्कात् समुत्पत्यतातं शयन्तं कुमारं हराश्लीष्टगात्रां भजे बालमूर्तिम्। कुमारेश सूनो गुहस्कन्दसेनपते शक्तिपाणि मयूराधिरूढः पुलिन्दात्मजाकान्तभक्तार्तिहारी प्रभोतारकारे सदा रक्ष मां त्वं प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारि वक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं द्रुतं मे दयालो भवाग्रे गुहात्वम्। कृतान्तस्य दूतेषु चण्डेषु कोपात् दहच्छिन्दिभिन्धीति मां तर्जयत्सु मयूरं समारुह्य माभीरिति त्वं पुरः शक्तिपाणिः ममायाहि शीघ्रं प्रणम्य सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारं न वक्तुं शमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा। सहस्राण्डभोक्ता त्वया शूरनाम हतस्तारकसिंहवक्त्रश्च दैत्यः ममान्तर्हृदिस्थं मनः क्लेशमेकं न हंसि प्रभो क्रीं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्तव धन्यं न याचे भवभक्तिरोधं सदा क्लुप्तबाधं ममाधिं द्रुतं नाशयो मासुत त्वम्। अपस्मारकुष्ठ क्षयार्शप्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवन्तत्र भूतिं विलोक्य क्षणात् तारकारे द्रवन्ते दृशि स्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना ममाशेषभावः। मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणां मन्त्यजाना कपि स्वार्थदाने गुहाद्दैव मन्यं न जाने कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च
स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चाति बालो भवान् लोकनाथः क्षमस्वापराधं समस्तं महेश नमः केकिने शक्तये चापि तुभ्यं नमच्छागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमन् जयापारधामन् जय मोहकीर्ते जयानन्तमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जय त्वं सदा मुक्तिदानेश सूनो भुजङ्गाख्यवृत्तेन क्लुप्तं स्तवं यः पठेत् भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलन्त्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरस्यः सदा बालरूपापि विज्ञाद्रिहन्त्री महादन्तिवक्त्रापि पञ्चास्य मान्या विधीन्द्रादिमृग्या गणेशाभिधामे विद्यतां श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्य हृदिध्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं भजे लोकपालं महादेवबालं यदा सन्निधानं गता मानवामि भवाम्भोधिपारं गतास्ते तदेव इति व्यञ्जयन् सिन्धुतीरे य अस्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धेस्तरङ्गा लयं यान्ति तुङ्गाः तथैवापदसन्निधिं सेव्यमाने इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तं गिरोमन्निवासे नरायेऽधिरूढः तदा पर्वते राजते ते धिरूढः इति वब्रुवन् गन्धशैलाधिरूढः सदेवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं शयामो गुहन्तं लसत्स्वर्णमूर्तिं
सखे मञ्जुलेत्यन्तशोणे मनोहारि लावण्य पीयूषपूर्णे मनःषट्पदे मे भवकेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैः भासमानां पणत्किङ्किणी मेखला शोभमानां लसद्धेमपट्टेन विद्योतमानं कटिं भावये स्कन्दते दीप्यमानाम् कन्या घना भोगतुङ्ग स्तनालिङ्गनाशक्त काश्मीररागं नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागं विधुक्लुप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणषण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदाक्षणमृगाङ्कायदि स्वः समुद्यन्त एव स्थिताश्चेत् समान्तात् सदा पूर्णबिम्बः कलङ्कैश्च हीना सदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यं स्फुरन्मन्दहासैः सहंसानि सञ्चत् कटाक्षावलि भृङ्गसङ्घोज्ज्वलानि सुधास्यन्ति बिम्बा धराणीश सूनो तवालोकये षण्मुखाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रन् दयास्यन्दिषु द्वादशस्वीक्षणेषु मयिषत्कटाक्षः सकृत्पातितश्चेत् भवेत्ते दयाशीलकानामहानिः सुतीक्ष्णोक्तवो मेऽसि जीवेति श्रद्धा जपन्मन्त्रमीशो मुदा जिघ्रते यान् जगद्भारभृद्भयो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो न 'मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डल श्रीलसत्कण्डभागः कटोपीतवासः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्तान् प्रसार्य वयत्यादराच्छङ्करे मातुरङ्कात् समुत्पद्यतातं श्रयन्तं कुमारं हराश्लीष्टगात्रां भजे बालमूर्तिम् कुमारेश सूनो गुहस्कन्दसेनपति शक्तिपाणि मयूराधिरूढः पुलिन्दात्मजाकान्तभक्तार्तिहारे प्रभो तारकारे सदा रक्ष मां त्वं प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारिवक्त्रे भयोत्कम्पिगात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं द्रुतं मे दयालो भवाग्रे गुहात्वम्
शक्तिपाणिः ममायाहि शीघ्रं प्रणम्य सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारं न वक्तुं शमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनाम हतस्तारकसिंहवक्त्रश्च दैत्यः ममान्तर्हृदिस्थं मनः क्लेशमेकं न हंसि प्रभो क्रीं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्तव धन्यं न याचे भवभक्तिरोधं सदा क्लुप्तबाधं ममाधिं द्रुतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठ क्षयार्षप्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवब्दत्र भूतिं विलोक्य क्षणात् तारकारे द्रवन्ते दृशि स्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना ममाशेषभावः मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणां मन्त्यजाना कपि स्वार्थदाने गुहाद्दैव मन्यं न जाने कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार मृगाः पक्षिणो दंशकाये च दुष्टाः तथा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्नासु दूरे विनश्यन्तु ते चूर्णितक्राञ्च शैलजनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चाति बालो भवान् लोकनाथः क्षमस्वापराधं समस्तं महेश नमः केकिने शक्तये चापि तुभ्यं नमच्छागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमन् जयापारधामन् जय मोहकीर्ते जयानन्तमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जय त्वं
नरस्यः सदा बालरूपापि विज्ञाद्रिहन्त्री महादन्ति वक्त्रापि पञ्चास्य मान्या विधीन्द्रादिमृग्या गणेशाभिधामे विद्धतां श्रियङ्कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्य प्रदीध्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं भजे लोकपालं महादेवबालं यदा सन्निधानं गतमानवामि भवाम्भोधिपारं गतास्ते तदेव इति व्यञ्जयन् सिन्धुतीरे य अस्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धेस्तरङ्गा लयं यान्ति तुङ्गाः तथैवापदसन्निधिं सेव्यमाने इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तं गिरोमन्निवासे नरायेधिरूढः तदा पर्वते राजते ते धिरूढः इति वब्रुवन् गन्धशैलाधिरूढः सदेवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं शयामो गुहन्तं लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणद्धं सखे मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदे मे भवकेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैः भासमानां पणत्किङ्किणी मेखला शोभमानां लसद्धेमपट्टेन विद्योतमानं कटिं भावये स्कन्दते दीप्यमानाम् पुलिन्देशकन्या घना भोगतुङ्ग स्तनालिङ्गनाशक्तकाश्मीररागं नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागं विधुक्लुप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्ड
शारदाश षण्मृगाङ्कायति स्वः समुद्यन्त एव स्थिताश्चेत् समान्तात् सदा पूर्णबिम्बः कलङ्कैश्च हीना तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यं स्फुरन्मन्दहासैः सहंसानि सञ्चत् कटाक्षावली भृङ्गसङ्घोज्ज्वलानि सुधास्यन्ति बिम्बधराणीश सूनो तवालोकये षण्मुखाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रन् दयास्यन्दिषु द्वादशस्वीक्षणेषु मयिषत्कटाक्षः सकृत्पातितश्चेत् भवेत्ते दयाशीलकानामहानिः सुतीक्ष्णोक्तवो मेऽसि जीवेति श्रद्धा जपन्मन्त्रमीशो मुदा जिघ्रते यान् जगद्भारभृद्भयो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डल श्रीलसत्कण्डभागः कटोपीतवासः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्तान् प्रसार्य वयत्यातराच्छङ्करे मातुरङ्कात् समुत्पद्यतातं शयन्तं कुमारं हराश्लीष्टगात्रां भजे बालमूर्तिम् कुमारेश सूनो गुहस्कन्दसेनपति शक्तिपाणि मयूराधिरूढः पुलिन्दात्मजाकान्तभक्तार्तिहारी प्रभो तारकारि सदा रक्ष मां त्वं प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारि वक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं द्रुतं मे दयालो भवाग्रे गुहात्वम् कृतान्तस्य दूतेषु चण्डेषु कोपात् दहच्छिन्दिभिन्धीति मां तर्जयत्सु मयूरं समारुह्य माभीरिति त्वं पुरः शक्तिपाणिः ममायाहि शीघ्रं प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारं न वक्तुं शमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनाम हतस्तारकसिंहवक्त्रश्च दैत्यः ममान्तर्हृदिस्थं मनः क्लेशमेकं न हंसि प्रभु क्रीं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्तव धन्यं न याचे भवभक्तिरोधं सदा कृपा
अपस्मारकुष्ठ शयार्ष प्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवप्तत्र भूतिं विलोक्य क्षणात् तारकारे द्रवन्ते दृशि स्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावः मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणां मन्त्यजाना कपि स्वार्थदाने गुहादैवमन्यं न जाने कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमारा मृगः पक्षिणो दंशकाये च दुष्टाः तथा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्राञ्चशैलजनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चाति बालो भवान् लोकनाथः क्षमस्वापराधं समस्तं महेश नमः केकिने शक्तये चापि तुभ्यं नमच्छागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमन् जयापारधामन् जय मोहकीर्ते जयानन्तमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जय त्वं सदा मुक्तिदानेश सूनो भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेत् भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलन्त्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरस्यः सदा बालरूपापि विज्ञाद्रिहन्त्री महादन्तिवक्त्रापि पञ्चास्य मान्या विधीन्द्रादिमृग्या गणेशाभिधामे विद्धतां श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्य हृदिद्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीधरं
वक्त्रम् यथाप्तेस्तरङ्गा लयं यान्ति तुङ्गाः तथैवापदः सन्निधिं सेव्यमाने इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तं गिरोमन्निवासे नरायेऽधिरूढाः तदा पर्वते राजते ते धिरूढाः इति वब्रुवन् गन्धशैलाधिरूढाः सदेवो मुदे मे सदा षण्मुखोऽस्तु। महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं शयामो गुहन्तं लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशन् सदा भावये कार्तिकेयं सुरेशम्। रणद्धं सखे मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदे मे भवकेशतप्तः सदा